वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य स्वमज्ञातिधनाख्यायाम् इति सूत्रम् अंतरं बहिर्योगोपसंव्यानयोः इति सूत्रं स्वरादिनिपातमव्ययम् इति सूत्रं च अधिकृत्य मया अध्याप्यते। अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य संग्रहेण वदामि। प्रथमतः स्वमज्ञातिधनाख्यायाम् इति सूत्रस्य अर्थः एवं आख्याग्रहणप्रयोजनम् अन्तरं बहिर्योगोपसंव्यानयोः इति सूत्रस्य अर्थः तस्य उदाहरणम् उपसंव्यानग्रहणानर्धक्यं बहिर्योगेन कृतत्वात् इति वार्तिकम् न वा शाटकयुगाद्यर्थम् इति वार्तिकं न वा अनर्धकमिति किम् उपसंव्यानग्रहणं न वा अनर्धकमिति प्रतिपादनं वस्तुतः तन्न प्रयोजनम् इति भाष्योक्तं समाधानम् अपुरीति वक्तव्यम् इति वार्तिकं वा प्रकरणे तीयस्य ङित्सूपसंख्यानम् इति वार्तिकम् अनन्तरं स्वरादिनिपातमव्ययम् इति सूत्रस्य अर्थः निपातसंज्ञा अव्ययसंज्ञा च उभे संज्ञे कर्तव्ये एव एका निपातसंज्ञैव अस्तु इति वक्तुं नैव शक्यते, एका अव्ययसंज्ञैव भवतु इत्यपि वक्तुं न शक्यते इति एते विषयाः अस्मिन् पाठ्यांशे मुख्यतया वर्तन्ते। अस्य पाठस्य संग्रहेण उपोद्घातः मया उच्यते। स्वमज्ञातिधनाख्यायाम् इति सूत्रस्य अर्थः मया प्रथमतः उच्यते अस्मिन् पाठे। ज्ञातिधनान्यवाचिनः स्वशब्दस्य जसि विकल्पेन सर्वनामसंज्ञा भवति। गणपाठात् सर्वत्र प्राप्ता या सर्वनामसंज्ञा सा जसि वा स्यात् इति। स्वे स्वाह इत्यर्थः। स्वशब्दात् जस् प्रत्यये विकल्पेन सर्वनामसंज्ञायां जसषि इति सूत्रेण षि आदेशे स्वे इति रूपं भवति। सर्वनामसंज्ञायाः अभावपक्षे स्वाह इति रूपं भवति। अत्र आत्मीयाः आत्मानः इति वा अर्थः। सूत्रे आख्यापदं किमर्थम् उपात्तम् इत्यपि वर्ण्यते। यदि आख्यापदस्य अभावे स्वे पुत्राः स्वे गावः इत्यत्रापि सर्वनामसंज्ञा निषेधः स्यात्, सर्वनामसंज्ञा न प्रवर्तेत, अतः आख्याग्रहणम् उपात्तम्। कथम् आख्याग्रहणेन तत्र सर्वनामसंज्ञा सिद्ध्यति इति विषयः तस्य पाठ्यांशस्य अध्यापनवेलायाम् अहम् अवश्यं वदिष्यामि। अनन्तरम् अन्तरं बहिर्योगोपसंव्यानयोः इति सूत्रस्य अर्थः वर्ण्यते। बहिर्योगे उपसंव्याने च अर्धे अंतरशब्दस्य गणपाठात् सर्वत्र प्राप्ता या सर्वनामसंज्ञा सा
जसि वा स्यात् इति सूत्रस्य अर्थः। अन्तरे अन्तरा वा गृहाः बाह्याः इत्यर्थः। अन्तरे अन्तरा वा शाटकाः परिधानीयाः इत्यर्थः। अनन्तरम् इदं वार्तिकं प्रवृत्तं महाभाष्ये उपसंयानग्रहणानर्धक्यं बहिर्योगेन कृतत्वात्। बहिर्योगशब्देनैव उपसंयानग्रहणं भविष्यति, अतः पृथक् सूत्रे उपसंयानग्रहणं मास्तु इति वार्तिकं प्रवृत्तम्। अनन्तरम् उपसंयानग्रहणस्य किञ्चित् प्रयोजनप्रदर्शनपरं वार्तिकं प्रवृत्तं न वा शाटकयुगाद्यर्थं न वा अनर्धकम् इति। उपसंयानग्रहणं नानर्धकं, शाटकयुगाद्यर्थं तत् उपसंयानग्रहणं भवेत् इति। वस्तुतः तदपि न प्रयोजनमिति महाभाष्ये प्रतिपादितम्। अनन्तरम् अपुरीति वक्तव्यम् इति। अन्तरं बहिर्योगोपसंयानयोः इति गणसूत्रं यद्वर्तते तत्र अपुरीति वक्तव्यम् इति। अन्तरायां पुरी इति तत्र उदाहरणं। तत्र पुर् शब्दार्थः यत्र न भासते तत्रैव अन्तरशब्दस्य सर्वनामसंज्ञा इति तस्य गणपाठपठितस्य सूत्रस्य अर्थः। अतएव अन्तरस्यां पुरी इति रूपं न भवति, किन्तु अन्तरायां पुरी इति रमायाम् इति वतु, न तु सर्वस्याम् इति वतु। अनन्तरं वा प्रकरणे तीयस्य ङित्सु उपसंख्यानम् इति वार्तिकम्। द्वितीयशब्दः तृतीयशब्दश्च तीयप्रत्ययान्तः द्वितीयशब्दः तृतीयशब्दः भवति। तस्मात् ङे प्रत्यये द्वितीया ङे तृतीया ङे इति स्थिते वा प्रकरणे तीयस्य ङित्सु उपसंख्यानमिति वार्तिकेन विकल्पेन सर्वनामसंज्ञा विधानात् सर्वनामसंज्ञायां द्वितीयस्मै इति रूपं भवति, सर्वनामसंज्ञायाः अभावे द्वितीयाय इति भवति। एवमेव तृतीयस्मै तृतीयाय इत्यपि। अनन्तरं स्वरादिनिपातमव्ययम् सूत्रस्य अर्थः वर्ण्यते। स्वर अन्तर् इत्यादयः स्वरादयः, च वा इत्यादयः निपाताः, एतेषां स्वरादीनां निपातानां च अव्ययसंज्ञा भवति इति सूत्रस्य अर्थः। अत्र एका आशंका आगता, एकैव संज्ञा अस्तु, अव्ययसंज्ञा वा निपातसंज्ञा वा, कुतः संज्ञाद्वयं क्रियते इत्युक्तौ उभे संज्ञे कर्तव्ये इत्युक्तं महाभाष्ये। यदि एका निपातसंज्ञैव क्रियते अर्थात् स्वरादीनां चादीनां च, तदा के दोषाः प्रवर्तन्ते इति उच्यते। एवम् एका अव्ययसंज्ञैव स्वरादीनां चादीनां निपातानां च यदि उच्यते तदा के दोषाः भवन्ति इत्यपि अस्मिन् पाठ्यांशे मया उच्यते। स्वमज्ञातिधनाख्यायाम् इति सूत्रं, स्वम् अज्ञातिधनाख्यायाम् इति पदच्छेदः। सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामपदम् अनुवर्तते, विभाषाजसि इति सूत्रं च अनुवर्तते। सूत्रे अज्ञातिधनाख्यायाम् इत्यत्र विग्रहः प्रदर्श्यते मया। ज्ञातिश्च धनञ्च ज्ञातिधने, ज्ञातिधनयोः आख्या ज्ञातिधनाख्या, न ज्ञातिधनाख्या अज्ञातिधनाख्या तस्याम् अज्ञातिधनाख्यायाम् इति समासः। स्वशब्दस्य चत्वारः अर्थाः सन्ति।
आत्मा आत्मीयं ज्ञातिः धनञ्च। तत्र अज्ञातिधनाख्यायाम् इति ज्ञातिधनयोः पर्युदासात् शिष्टयोः अर्धयोः अर्थात् आत्मनि आत्मीये च स्वशब्दस्य जसि सर्वनामसंज्ञा विकल्प्यते। इदानीं सूत्रस्य निष्कृष्टः अर्थः उच्यते। तथा च ज्ञातिधनान्यवाचिनः स्वशब्दस्य गणपाठात् सर्वत्र विभक्तौ प्राप्ता या सर्वनामसंज्ञा सा जसि वा स्यात् इति। स्वे स्वाः इत्युदाहरणम्। आत्मीयाः आत्मानः इति वा अर्थः। ज्ञातिधनवाचिनस्तु स्वशब्दस्य सर्वनामसंज्ञायाः अभावात् स्वा जस् इति स्थिते जससि इति सूत्रेण शी आदेशः न प्रवर्तते, किन्तु रामाः इतिवत् स्वशब्दात् जसि स्वाः इत्येव रूपं भवति। ज्ञातयः अर्थाः वा तस्य अर्थः। स्वमज्ञातिधनाख्यायाम् इति सूत्रे आख्याग्रहणं किमर्थमिति विचारः क्रियते। आख्याग्रहणं किमर्थमिति भाष्यस्य अयमाशयः। स्वे पुत्राः स्वे गावः इत्यत्र स्वशब्दः आत्मीयत्वमेव ब्रवीति। आत्मीयत्वेनैव ततः स्वशब्दात् प्रतीतिः, न तु धनत्वादिना प्रतीतिः। पुत्रादिशब्दास्तु ज्ञातिधनयोः वर्तन्तां, स्वशब्दस्तु आत्मीयरूप अर्थे एव वर्तते। एवञ्च स्वे पुत्राः स्वे गावः इत्यादावपि स्वशब्दस्य प्रतिषेधः अर्थात् सर्वनामसंज्ञा प्रतिषेधः न भविष्यति स्वाजस् इत्यवस्थायाम्। अतः आख्याग्रहणं सूत्रे अस्मिन् मास्तु इति प्रश्नः। समाधानम् उच्यते। असति आख्याग्रहणे स्वे पुत्राः इत्यादौ स्यादेव सर्वनामसंज्ञा प्रतिषेधः। जसि स्वशब्दस्य विकल्पेन यः सर्वनामसंज्ञाभिः वर्तते तस्य स्वे आत्मानः स्वे आत्मीयाः इत्यत्र चरितार्थः। एवञ्च आख्याग्रहणस्य अभावे स्वे पुत्राः इत्यादौ कथं प्रतिषेधः प्राप्नोति इत्युक्तौ उच्यते। अत्रापि आत्मीयत्वं प्रवृत्तिनिमित्तम् उपादाय स्वशब्दः कस्मिन्नर्थे वर्तते? ज्ञातिधनयोः अर्थे वर्तते। यतः स्वे पुत्राः स्वे गावः इति पुत्रादिभिः साकं स्वशब्दस्य समानाधिकरण्यम् अस्ति। समानाधिकरण्यं नाम एकविभक्तिकत्वम् अत्र। एवञ्च स्वशब्दः ज्ञातिधनयोः अर्थे वर्तते इति कृत्वा स्वे पुत्राः स्वे गावः इत्यत्र सर्वनामसंज्ञा न स्यात्। अतः आख्याग्रहणं कर्तव्यम्। आख्याग्रहणे तु नात्र दोषः। स्वशब्दो ह्यत्र आत्मीयस्य आख्या, न तु ज्ञातिधनयोः आख्या। अतः अज्ञातिधनाख्यायामित्युक्तौ स्वे पुत्राः स्वे गावः इत्यत्र सर्वनामसंज्ञा सिद्धिः
भवत्येव। अन्तरं बहिर्योगोपसंयानयोः इति सूत्रम्। अन्तरं बहिर्योगोपसंयानयोः इति पदच्छेदः। सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामपदम् अनुवर्तते। विभाषाजसि इति सूत्रम् अनुवर्तते। सिद्धान्तकौमुद्याम् अयमर्थः प्रतिपादितः। बाह्ये परिधानीये च अर्धे अन्तरशब्दस्य गणपाठात् सर्वत्र या प्राप्ता सर्वनामसंज्ञा सा जसि वा स्यात् इति सूत्रस्य अर्थः। कथं बाह्ये परिधानीये च अर्धे इति तस्य अंशस्य अध्यापनकाले अहं वदामि। अयं तु सामान्यतः सूत्रस्य अर्थः। अन्तरे अन्तरा वा गृहाः इत्युदाहरणम्। बाह्याः इत्यर्थः। अन्तरशब्दात् जसि अन्तरं बहिर्योगोपसंयानयोः इति सूत्रेण विकल्पेन सर्वनामसंज्ञायां सर्वनामसंज्ञाप्रयुक्तश्चीयादेशे अन्तरे इति रूपं भवति। सर्वनामसंज्ञायाः अभावपक्षे प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे अन्तराः इति रूपं भवति। बाह्याः इत्यर्थः। अन्तरे अन्तरा वा शाटकाः इति अन्यदुदाहरणम्। अत्र उपसंयानमर्थः परिधानीयाः इत्यर्थः। महाभाष्ये इदं वार्तिकं प्रवृत्तं सूत्रे उपसंयानग्रहणानर्थक्यं बहिर्योगेन कृतत्वात् इति। अन्तरं बहिर्योगोपसंयानयोः इति सूत्रे उपसंयानग्रहणम् अनर्थकम्। कुतः? बहिर्योगेन कृतत्वात्। बहिर्योगे इत्येव सिद्धम्। अत्र प्रदीपे कैयटेन एवमुक्तम्। बहिः इति अनावृतो देशः, तेन योगः बहिर्योगः। अनावृतदेशेन सम्बन्धः बहिर्योगः कस्य भवति? बाह्यस्य भवति इति कृत्वा अन्तरे गृहाः इत्यस्य नगरबाह्याः गृहाः उच्यन्ते। यदा तु बहिःशब्देन बाह्यः उच्यते, अनावृतदेशस्थः उच्यते, तदा बाह्येन योगः बहिर्योगः इति। तदा नगराभ्यन्तरे ये गृहाः वर्तन्ते ते उच्यन्ते। उभयथापि स्मर्यते इति। एवञ्च बहिर्योगेनैव सिद्धत्वात् उपसंयानग्रहणम् अस्मिन् सूत्रे अनर्थकम्। उपसंयानग्रहणानर्थक्यं बहिर्योगेन कृतत्वात् इति वार्तिकस्यैव अर्थः विवरणरूपेण मया उच्यते। एतावत्पर्यन्तं बहिर्योगे इत्यस्य द्विधा अर्थः व्याख्यातः। एवम् उपसंयानशब्दोऽपि कर्मकरणार्थभेदात् भिन्नार्थः। उपसंवीयते असौ इति उपसंयानं, परिधीयते इत्यर्थः। कर्मणि व्युत्पत्तिः। उपसंवीयते परिवेष्ट्यते शरीरम् अनेन इति उपसंयानम्, इयं करणे व्युत्पत्तिः। एवञ्च उपसंयानशब्दस्य द्विधा अर्थः आगतः किल। इतः प्राक् मया बहिर्योगशब्दस्यापि द्विधा अर्थः उक्तः। इदानीं या कर्मणि व्युत्पत्तिः उपसंवीयते असौ इत्युपसंयानमिति या कर्मणि व्युत्पत्तिः, तत्र
बहिर्योगशब्दस्य द्वितीयव्याख्यानं योजनीयम्। बाह्येन योगः बहिर्योगः इति। यदा उपसंवीयते अनेनेति उपसंव्यानमिति करणव्युत्पत्तिः, तदा आद्यव्याख्यानेन योजनीयम्। बहिर्योगः इति। बहिः अनावृतप्रदेशः, तेन योगः इति। एवञ्च उपसंवीयते असौ इति वा उपसंवीयते अनेना इति वा उपसंव्यान शब्दस्य अर्थः वर्ण्यते चेत् तदानीमपि अर्थद्वयेपि सर्वदा बहिर्योगः सिद्धः इति कृत्वा बहिर्योगपदेनैव इष्टार्थे सिद्धे उपसंव्यानग्रहणम् अनर्थकम्। एतदुपरि महाभाष्ये उपसंव्यानग्रहणस्य प्रयोजनप्रदर्शनपरम् एकं वार्तिकम् आरब्धम्। न वा शाटकयुगाद्यर्थम् इति। न वा अनर्थकम् उपसंव्यानग्रहणं तच्च कर्तव्यमेव। किमर्थं? शाटकयुगाद्यर्थं तर्हि इदं स्यात् इति। यत्र शाटकद्वयं वर्तते तत्र न विज्ञायते किमन्तरीयं किमुत्तरीयमिति। तथा च शाटकयुगपरिधानसन्दर्भे यत्र शाटकयुगं परिधीयते तत्र उभयसंग्रहार्थम् उपसंव्यानग्रहणम् इति। महाभाष्ये इदमुक्तं वस्तुतः शाटकयुगाद्यर्थम् उपसंव्यानग्रहणं नावश्यकम् इति। भाष्ये एवं वर्तते। अत्रापि य एष मनुष्यः प्रेक्षापूर्वकारी भवति निर्ज्ञातं तस्य भवति इदमन्तरीयम् इदमुत्तरीयम् इति। अयि भोः पश्यन्तु, यथा उपसंव्यानत्वं भाविबुद्ध्या, इदानीं तदेव वस्त्रं यद् बहिः दृश्यते तत् उपसंव्यानं कथं भवेत्? तस्मिन् उपसंव्यानत्वं कथं भवेत्? अर्थात् भाविबुद्ध्या। एवञ्च उपसंव्यानत्वं यथा भाविबुद्ध्या व्यवस्थाप्यते तथैव बहिर्योगोऽपि भाविबुद्ध्या। बहिर्योग इति स्मर्यते। तेन परम्परया शाटकयुगविषयेऽपि बाह्य सम्बन्धस्य सिद्धिः अस्ति इति कृत्वा न दोषः इति उद्योतः। एवञ्च शाटकयुगाद्यर्थमपि उपसंव्यानग्रहणं नावश्यकम् इति सिद्धम्। महाभाष्ये अपुरीति वक्तव्यम् इति वार्तिकम् आरब्धम्। अन्तरं बहिर्योगोपसंव्यानयोः इति गणसूत्रे अपुरीति वक्तव्यम् इति वार्तिकं वक्तव्यम् इति आशयः। अन्तरं बहिर्योगोपसंव्यानयोः इति गणसूत्रेण सर्वत्र विभक्तौ नित्यं सर्वनामसंज्ञा या प्राप्ता तद्विधायक गणसूत्रे अपुरीति वक्तव्यम् इति। पूशब्दस्य विशेष्यत्वे सर्वनामसंज्ञा न भवति इत्यर्थः। अतः अन्तरायां पुरी इत्यत्र पूशब्दस्य विशेष्यत्वात् अन्तराशब्दस्य
सर्वनामसंज्ञा न भवति, अतः सर्वनाम्नस्याढ्रस्वश्च इति सूत्रं न प्रवृत्तम्, अन्तरायां पुरी इत्येव भवति, अन्तरस्याम् इति न भवति। अयि भोः, अन्तरं बहिर्योगोपसंव्यानयोः इति सूत्रे अन्तरशब्दः पठितः, गणपाठे अन्तरशब्दः वर्तते, अन्तराशब्दः नास्ति, कथमत्र सर्वनामसंज्ञा इति भवन्तः पृच्छेयुः। अत्र इदं समाधानं प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमिति परिभाषया अन्तरशब्दपाठेपि अन्तराशब्दस्यापि सर्वनामसंज्ञा प्रवर्तते। अयि भोः, सर्वादिगणे सर्वशब्दः पठितः, सर्वाशब्दस्य सर्वनामसंज्ञा प्रवर्तते वा न प्रवर्तते वा? प्रवर्तते किल? एवमेव अन्तरशब्दपाठेपि लिङ्गविशिष्टपरिभाषया अन्तराशब्दस्यापि सर्वनामसंज्ञा प्रवर्तते, सा च सर्वनामसंज्ञा पूशब्दस्य विशेष्यत्वे न भवति इति अपुरीति वक्तव्यमिति वार्तिकस्य अर्थः। वा प्रकरणे तीयस्य ङित्सूपसंख्यानम् इति वार्तिकम्। विभाषाजसीति विभाषाधिकारे तीयप्रत्ययान्तस्य ङित्सु परेषु सर्वनामसंज्ञावचनं कर्तव्यम् इति वार्तिकस्य अर्थः। द्वितीयस्मै द्वितीयाय, तृतीयस्मै तृतीयाय इत्याद्युदाहरणम्। द्वितीयशब्दः तीयप्रत्ययान्तः, तृतीयशब्दश्च तीयप्रत्ययान्तः। अतः वाप्रकरणे तीयस्य ङित्सूपसंख्यानम् इति वार्तिकेन द्वितीया ङे तृतीया ङे इत्यवस्थायां विकल्पेन सर्वनामसंज्ञायां सर्वनामसंज्ञा सद्भावे सर्वनाम्नस्मै इति सूत्रेण स्मय्यादेशे द्वितीयस्मै इति रूपं भवति। सर्वनामसंज्ञायाः अभावपक्षे रामाय इति वत् ङेर्यः इति सूत्रेण ङे प्रत्ययस्य आदेशे सुपिचेति दीर्घे द्वितीयाय इति रूपं भवति। एवमेव तृतीया ङे इत्यत्रापि सर्वनामसंज्ञायां तृतीयस्मै इति भवति, सर्वनामसंज्ञायाः अभावे तृतीयाय इति भवति। वा प्रकरणे तीयस्य ङित्सूपसंख्यानम् इति वार्तिकम् आरब्धं किल? अयि भोः, विभाषा द्वितीया तृतीयाभ्याम् इति सूत्रमस्ति। सूत्रस्य अयमर्थः आभ्यां ङितः स्याट् स्यात् आपश्च ह्रस्वः इत्यर्थः। द्वितीयस्यै द्वितीयायै इति रूपे भवतः द्वितीया शब्दात् ङे प्रत्यये विभाषा द्वितीया तृतीयाभ्याम् इति सूत्रेण स्याडागमे ह्रस्वे च द्वितीयस्यै भवति। अर्थात् सर्वनामसंज्ञापक्षे इत्यपि अस्माभिः वक्तुं शक्यते। स्याडागमस्य आपः ह्रस्वस्य च अभावे अथवा सर्वनामसंज्ञायाः अभावपक्षे द्वितीयायै इति रूपं भवति। इदानीं वाप्रकरणे तीयस्य ङित्सूपसंख्यानम् इति वार्तिकारम्भे सूत्रं नावश्यकम्। द्वितीया ङे तृतीया ङे इत्यत्रापि वाप्रकरणे तीयस्य ङित्सूपसंख्यानम् इति वार्तिकेनैव वैकल्पिकसर्वनामसंज्ञा सिद्ध्यति द्वितीयस्यै द्वितीयायै इति रूपे भवतः। परन्तु इदमत्र आलोचनीयं, विभाषा द्वितीया तृतीयाभ्यामिति सूत्रं रचनीयं वा अथवा वाप्रकरणे
द्वितीयस्य ङित्सूपसंख्यानम् इति वार्तिकं वा रचनीयं, विभाषा द्वितीया तृतीयाभ्यामिति सूत्रं वा रचनीयम् इति। किमत्र ज्यायः इति प्रश्नः। भाष्ये इदमुक्तम् उपसंव्यानमेवात्र ज्यायः इति। सूत्रं नारम्भणीयं वा प्रकरणे तीयस्य ङित्सूपसंख्यानमिति सूत्रमेव इति वार्तिकमेव आरच्यते, तदानीम् इदमपि सिद्धं भवति द्वितीयस्मै द्वितीयाय इति, तृतीयस्मै तृतीयाय इति। तत्र विभाषा द्वितीया तृतीयाभ्यामिति सूत्रं तु न प्रवर्तते, आकारान्त द्वितीया शब्दस्य अभावात्। वार्तिके स्वीकृते तु द्वितीयस्मै इति रूपमपि भवति, द्वितीयस्यै इति रूपमपि भवति। एवञ्च आवश्यके तस्मिन् वार्तिके तेनैव सिद्धे विभाषा द्वितीये इति सूत्रम् अदृष्टार्थमेव इति अस्माभिः मन्तव्यम्। स्वरादिनिपातमव्ययम् इति अन्तिमं सूत्रम् अस्मिन् पाठे। स्वरादिनिपातम् अव्ययम् इति पदच्छेदः। स्वरादयश्च निपाताश्च एतेषां समाहारः स्वरादिनिपातम् इति। स्वर् अन्तर् प्रातर् इत्यादयः स्वरादयः, च वा हा अह इत्यादयः चादयः निपाताः। स्वरादयः निपाताश्च अव्ययसंज्ञाः स्युरिति सूत्रार्थः। इदानीं स्वर् शब्दात् अव्यय संज्ञकात् प्रथमैकवचने सुप्रत्यये स्वर् सु इति स्थिते अव्ययादाप्सुपः इति सूत्रेण सुपो लुकि स्वर् विसर्गे स्वः इति रूपं भवति। स्वर्गवाची अयं शब्दः। एवं च इति निपातः स्वीक्रियताम्। अस्यापि अव्ययसंज्ञायाम् एतस्मात् जातस्य प्रथमैकवचनस्य सुप्रत्ययस्य अव्ययादाप्सुपः इति सूत्रेण लुकि च इति रूपं भवति। अयभोः सुप्रत्ययः क्रियते, तस्य लुगपि क्रियते, किं प्रयोजनम् इति भवन्तः पृच्छेयुः। इदं समाधानम् अवश्यं सुबन्तेन भाव्यम्, अपदं न प्रयुञ्जीत, पदस्यैव प्रयोगः कार्यः इत्येतदर्थं सुबुत्पत्तिः अवश्यं वक्तव्या, अनन्तरं लुग् भवेत्। एवञ्च स्वरादयः निपाताश्च अव्ययसंज्ञाः स्युरिति सूत्रार्थः। इदानीं निपाताः चादयः वर्तन्ते किल, चादिष्वेव स्वरादयः पठ्यन्ताम्। स्वरादीनां पृथक् पाठः किमर्थः? तदानीम् एकं लाघवमस्ति, यदि चादिषु स्वरादयः पठ्यन्ते तदानीं निपातमव्ययम् इति सूत्रेणैव अलम्। स्वरादिपदं न योजनीयम्। एवञ्च चादिषु स्वरादिपाठः कुतः नोच्यते इति शङ्का अस्ति। चादिषु स्वरादिपाठः वक्तुमशक्यः। पश्यन्तु, चादयो सत्वे इति सूत्रेण चादीनाम् असत्ववचनानां निपातसंज्ञा उच्यते। स्वरादीनां पुनः सत्ववचनानाम् असत्ववचनानाञ्च अव्ययसंज्ञा इष्यते। पश्यन्तु, स्वस्ति वाचयति इति प्रयोगः, स्वः पश्य इति स्वरशब्दस्य द्वितीयान्तप्रयोगः, स्वर्गं पश्य इति। स्वः आगतः, अत्र पञ्चम्यर्थः। एवञ्च तत्र तत्र सत्ववचनत्वं दृश्यते इति कृत्वा केवल असत्ववचनेषु चादिषु स्वरादीनां पाठः अशक्यः इति सिद्धम्। किमर्थम्? उभे संज्ञे क्रियेते, एका निपातसंज्ञेव स्यात्। अत्र शास्त्रे
अव्ययसंज्ञापि वर्तते निपातसंज्ञापि वर्तते। एका निपातसंज्ञेव अस्ति। इदानीम् अष्टाध्याय्यां सूत्रपाठः एवं भवति। प्राग्रीस्वरान्निपाताः स्वरादीनि चादयो सत्त्वे इति सूत्रन्यासः भवति। एवञ्च चादीनां स्वरादीनाञ्च एकेव निपातसंज्ञा अस्तु। चादिषु स्वरादीनां पाठः मास्तु, परन्तु स्वरादीनां चादीनां च निपातसंज्ञेव अस्तु इत्युक्तौ उच्यते नैवं शक्यम्। निपात एकाजनाङ् इति सूत्रेण प्रगृह्यसंज्ञा विधीयते किल। एकाजरूपस्य निपातस्य आङ् भिन्नस्य सा प्रगृह्यसंज्ञा स्वरादीनामपि एकाचां प्रसज्येत। स्वरादिगणे अव्ययसंज्ञाविधायकं तद्धितश्च सर्वविभक्तिः इति सूत्रं कृण्मेजन्तः इति सूत्रञ्च पठ्यते। एवञ्च कवा इव क्वेव इति प्रयोगः। अत्र किमोत् इति सूत्रेण अत् प्रत्ययः तत्र वर्तते कवा इत्यत्र। एवञ्च तद्धितश्च सर्वविभक्तिः इति सूत्रेण क्वशब्दस्य अव्ययसंज्ञा वर्तते। स्वरादिगणपठितत्वेन अव्ययसंज्ञा इत्यपि वक्तुं शक्यते। तस्य निपातसंज्ञा यदि भवेत् तर्हि एकाच निपातरूपत्वेन तत्र निपात एकाजनाङ् इति सूत्रेण प्रगृह्यसंज्ञा स्यात्। प्रगृह्यसंज्ञायां प्लुतप्रगृह्या अचनित्यम् इति सूत्रेण प्रकृतिभावः स्यात्, आद्गुणः न स्यात्, क्वेवा इति रूपं न सिद्ध्येत्। एवमेव दक्षिणादाचित्य आचोपि प्रगृह्यसंज्ञा स्यात् तस्मिन् उदाहरणे। अतः एका निपातसंज्ञेव वक्तुं शक्यते इति कदापि न वक्तव्यम्। उभे संज्ञे अत्र वक्तव्ये एव। तत्र किमर्थम् उभे संज्ञे वक्तव्ये इत्यत्र एका निपातसंज्ञेव अस्तु इति यदुक्तं तत्र दोषः प्रदर्शितः। अतः सः न्यासः मास्तु। एका अव्ययसंज्ञेव अस्तु। इदानीम् अष्टाध्याय्याम् एवं सूत्रन्यासो भवति। प्राग्रीस्वरादव्ययं स्वरादीनि चादयो सत्त्वे इति पाठः भवति। एवञ्च निपातसंज्ञा मास्तु, स्वरादीनां चादीनां च अव्ययसंज्ञेव भवतु इत्युक्तौ इदं समाधानम् उच्यते। अयि भोः, एका अव्ययसंज्ञा वक्तुं नैव शक्यते। अव्यये नैकुनिपातानाम् इति पूर्वपदप्रकृतिस्वरविधायकं सूत्रं वर्तते। इदानीं पश्यन्तु, निपातपदेन तत्र यदा चादीनां ग्रहणं भवति तथा स्वरादीनामपि ग्रहणं भवेत्। अतः तद्वारणार्थं तस्मिन् पूर्वपदप्रकृतिस्वरविधायकशास्त्रे नैकुनिपातानामिति परिगणनवार्तिके निपातपदस्थाने गरीयसान्यासेन च वा हा अह इत्यादीनां परिगणनं कर्तव्यं भवति। किमर्थं? स्वरादीनां व्यावृत्त्यर्थं। तच्च महद्गौरवम्। अतः पृथक् पृथक् ग्रहणं कर्तव्यं। स्वरादीनाम् अव्ययसंज्ञा, चादीनां निपातसंज्ञा इति। एवञ्च उभे संज्ञे
अवश्यं कर्तव्ये इति सिद्धान्तः।